शांति शांति कृष्ण भगवान की जयदेव भगवान दे। की जय का विश्वनाथ भगवान की जय ओ नम पार्वती से हर श्री देव भगवान

शङ्कराचार्य मध्यमा अस्मस्त्रीगुरुपर्यन्ता मन्ये गुरुपरम्परा अपवित्र पवित्रो वा सर्वावसांगतोऽपि वा ह्यस्मरे पुण्डरी सभायाभ्यन्तरसुचिः आवाहनं नारायणं पाद्मभवं वसिष्ठं शक्तिं च तत्पुत्रपराशरं च व्यासं शुकम् स्मृति पुरा आलयं करुणालयम् नमामि शंकरं शङ्करम् शंकरं शङ्करं शङ्कराचार्येषाम् आदराय सूत्रभाष्यकृतो वन्ते भगवन्तो नुना यद्वारे सिद्धिं विधत्ते निशं श्रीमत्तं जगद्गुरुपदं शर्मदं ब्रह्मानन्दसरस्वती गुरुवरं ध्यायार्मि ज्योतिर्मयम् आवाहनं समर्पयामि श्रीगुरुचरं कमलभ्योन्महम् आसनं स्नानं वस्त्रं

यत् गुरुमिहितं एना तस्मै श्री गुरुवे नमः पुष्पांजलिं समर्पयामि श्री गुरुचरणकमल्यभ्यः ॐ शांति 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 शुभं भवतु शुभं भवतु शुभं भवतु